श्रीगुरुभ्यो नमः। हरिः ॐ गणनां त्वा गणपतिगुं हवामहे कविं कवीन उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतः न शृण्वन्नोतिभिस्सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामभित्रयवतो गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वोपजीवति हरिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरोऽध्याताध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्धेन्तं विश्वशम्भुवं पद्मघोषप्रतीकाशकं हृदयं चाप्यदामकम् अधो निश्चावितस्यान्तेनाभ्यामुपरि तिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्थलं भत्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मम् तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽघ्रपग्रुपजन् तिष्ठन्नाहारमजिरक्तविः वीर्यघोर्दुमदश्याहीरश्मयस्तस्य सन्तता सन्धापयति स्वं देहमापादतलमस्तकः तस्य मध्ये मण्डिशिखाणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे पवाश्वरः हैवारशूकवत्तन्वे पीताभास्पत्कणोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरि सेन्द्रस्वोक्षरः परमश्वराट् हृतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ अभ्यस्सम्भूत पृथिव्यैरसाक्ष विश्वकर्मणः समवर्तथादि तस्य त्वष्टा विततद्रूपमेधि तत्पुरुषस्य विश्ववाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु तमसः परस्तात् तमेवं विद्वान्नमृतैः भवति अन्यः पन्था विद्यते यनाय प्रजापतिश्चर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरेर्थेनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुषाय ब्राह्मये रुषं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसेः ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अपुं मनिषाणाम् गर्भं मनिषाणाम् तच्छय्योरावृणीमहे दातुं यज्ञाय
गातुं यज्ञपते दैवीर्ध्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं षण्णोऽस्तुधिपतेः चतुष्पते ॐ शान्तिः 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 ॐ न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशो परेण नाखं निहितं गुहाय विभ्राजते दध्यतयोऽभिशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगा यतयः शुद्धसत्त्वाः हे ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे तह्रं विभापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसग्रस्तम् तत्रापि दघ्रं गगनं विशोगत्तस्मिन् यदन्तः तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्तेन प्रविष्टितः तस्य प्रकृतिवेदस्य परस्वमहेश्वरः सहना भवतु सहनो भुनक्तु सह दीर्घं कर्मवहै तेजस्विनावधीतमस्तु मा विद्विषावहैः ॐ शान्तिः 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 अदक्षरपदभ्रष्टं मात्राहीनं भवेत् तत्सर्वं संवृतां देव नारायणि नमोऽस्तु ते गोविन्दमात्राणि अदभाराक्षराणि च न्यूनानि चातिरिक्तानि समस्वसाईश्वरः अपराधसहस्राणि प्रियन्तेऽहं निसंवयः आसो इति मामत्र समस्वसाईश्वरः अन्यथा शरणं नास्ति तवेव शरणं मम तस्मात् कारुण्यभावेन तत्सरक्षसाईश्वरः हरिः ॐ दत्तश्री साईश्वरात्मनमस्तु श्रीगुरुभ्यो नमः हरिः ॐ स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीमहीषाः यो ब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ॐ शरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं
दया करो माँ शिवशंकरी कृपा करो माँ
सत्य साई बाबा जी की